संस्कृत भाषा निरतेभ्यः प्रियेभ्यः संस्कृत साप्ताहिकी श्रोतृभ्यः नमस्कारः। अहमस्मि कार्यक्रमस्य उद्घोषकः पुनीत त्रिपाठी। सर्वादौ सुभाषित वचनमेकं शृण्मः। मनःशुद्धि विषयकं सुभाषितं प्रस्तौति पुरुषोत्तम शर्मा। भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्बुभिर्दूरविलोम्बिनो घनः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एवैष परोपकारिणां। भावार्थः समयानुसारं वृक्षेषु फलानि जायन्ते, फलभारेण ते वृक्षाः नम्राः भवन्ति। तथैव नवजलैः परिपूर्णाः मेघाः अवनताः भवन्ति, भूमिं प्रति आयान्ति, वृष्टिं च कुर्वन्ति। अस्मिन् संसारे बहवः परोपकारिणाः जनाः सन्ति। स्वसमृद्धिकाले ते औद्धत्यं न प्रकटयन्ति। ते सहृदयाः विनम्राः च सन्तः सदैव परोपकाराय यत्नशीलाः भवन्ति। ते परोपकारं व्रतरूपेण धारयन्ति। उक्तं च व्यासमहर्षिणा परोपकारः पुण्याय पापाय परपीडनम्। अर्थात वृक्ष पर फल लगने के बाद वह नीचे झुक जाता है। बादल भी नया जल भर जाने के बाद बरसते हैं। ठीक उसी प्रकार सत्पुरुष लोग समृद्धि आने के बाद भी अनुद्धत रहते हैं। यह परोपकारियों का स्वभाव है। धन्यवाद। श्रोतारः, भगवत्कृपा प्राप्तये साधुभिः अनेके मार्गाः अन्वेष्टिताः। तेषु मार्गेषु अन्यतमास्ति देवस्तुतिः। तामेकां स्तुतिं स्वीकृत्य अत्र उपस्थितः विद्यते नरेन्द्रदत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति संजीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो।
तस्मात् त्वमेव शरणं मम दीनबन्धो। प्रियाः श्रोतारः, श्रुतास्माभिः सुमधुरा स्तुतिः। अधुना देशविदेशयोः समसामायिकवार्ताः, अन्ताराष्ट्रियवार्ताः, क्रीडावार्ता च समादाय आगच्छति अस्मदीया सहयोगिनी मुदिता। भारत सिंगापुर देशाभ्यां नागरिक उड्डयने, अन्तरिक्षे कौशल विकासे, डिजिटल परिसम्पत्तौ, नवाचारे, हरित तथा डिजिटल शिपिंग कॉरिडोर इत्यस्मिन् च 5 सन्धौ हस्ताक्षराणि कृतानि। कृषिमन्त्री शिवराज सिंह चौहानः जलौघ प्रभाविते सीमावर्ती राज्यस्य स्थितिं परिज्ञातुं पंजाब राज्यं प्राप्तः। अमुने केन्द्र सर्वकारस्य पक्षतः राज्याय पूर्ण सहयोगस्य आश्वासनं प्रदत्तम्। देशे शिक्षक दिवसोत्सवः महतोल्लासेन परिपालितः। प्रधानमन्त्री नरेन्द्र मोदी राजधान्यां दिल्ल्यां राष्ट्रिय पुरस्कार विजेत्रेभ्यः शिक्षकेभ्यः संवादम् अकरोत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना वस्तु एवं सेवा करः तर्कसङ्गतं विधातुं स्वतन्त्रतायाः पश्चात् बृहत्तमः परिष्कारः प्रतिपादितः। श्रोतारः, अधुना समागतः ज्ञानविज्ञान प्रभागः, यत्र श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये योग विज्ञान विभागे सहायकाचार्येण प्रोफेसर रमेश कुमार वर्येण सह दिव्यानंद झा इत्यनेन साधितः साक्षात्कारः प्रस्तूयते। नमो नमः। अद्य अस्माभिः साकं संवादार्थम् उपस्थिताः वर्तन्ते संस्कृति समाराधन तत्पराः, अनेक पुरस्कारैः सम्मानैः च अलङ्कृताः प्रथिताः योगाचार्याः प्रोफेसर रमेश कुमार वर्याः। एते नवदिल्ल्यां श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये योग विज्ञान विभागे सहायकाचार्यरूपेण कार्यपराः विद्यन्ते। एते योगक्षेत्रे अनुसन्धान विशेषज्ञत्वं धत्ते। सम्मान्य महोदयाः, स्वागतमस्ति भवतां संस्कृत साप्ताहिकीति कार्यक्रमेऽस्मिन्। डॉक्टर रमेश वर्याः, एतत्तु विदितमेव यत् भवन्तः योगशास्त्र प्रवीणाः। अध्ययनकाले भवन्तः विश्व योग स्पर्धा विजेतारः च आसन्। सम्प्रति विश्वस्मिन् अपि विश्वे योगस्य प्रचारं कुर्वन्ति। किन्तु भवत्सु योगे रुचिः प्रवृत्तिः वा प्रारम्भे कथं जागृता? कृपया श्रोतृजनेभ्यः प्रोच्यतां, येन नवयुवकाः अपि प्रेरिताः भवेयुः। नमो नमः। अनेकशः धन्यवादः दिव्यानंद महोदय। मम प्रारंभिकी शिक्षा हरियाणा प्रदेशे झज्जर जनपदे बिरड ग्रामस्य प्राथमिक विद्यालये अभवत्। ततः झज्जरस्थे गुरुकुल महाविद्यालये, दिल्ल्यां गौतम नगरस्थे गुरुकुल महाविद्यालये चेत्यादिः संस्थासु अध्ययनपरः अहं योगकर्मणि सम्प्रवृत्तः। यस्मात् कारणात् मम योगे अभिरुचि उत्पन्ना। तदनन्तरं विविधः स्पर्धासु सहभागं कृतवान्। हरियाणा राज्ये, दिल्ली राज्ये च अनेकवारं स्वर्णपदकं प्राप्तवान्। अहं राष्ट्रीय अन्ताराष्ट्रीय स्तरयोः अपि अनेकवारं स्वर्णपदकं लब्धवान्। 2000तमे वर्षे 2003 वर्षे च योग ओलम्पिक क्रीडायां भागं ग्रहणाय सौभाग्यं प्राप्तवान्, यत्र अहं देशस्य प्रतिनिधित्वं कृत्वा प्रथमं स्थानं स्वर्णपदकं च अलभे। एतेषां स्वर्णपदकानां कृते आचार्य हरपाल शास्त्री, राकेश शास्त्री, आचार्य विजयपाल योगार्थी, स्वामी परमानंद महाराज वर्येभ्यः अनेकेभ्यः च सर्वेभ्यो गुरुभ्यः अहं श्रेयं ददामि। एतत् सर्वं तेषां मार्गदर्शनेन आशीर्वचोभिः च एवं सम्भवः अभवत्। अद्यत्वे केचन जनाः शास्त्रज्ञानस्य अभावात् स्वः मनसः योगं विकृतीकृत्य असम्यक् रूपेण प्रचारयन्ति। ततः यथा हॉट योगा, बियर योगा, वाटर योगा इत्यादयः।
एतै मूढ़ै योग विभिन्ने नामभिः योगः विकृति क्रियते। वस्तुतः योगः समाधिः अस्ति। समाधिं च प्राप्तुम् आत्मसंयमस्य आवश्यकता भवति। तथा च आत्मसंयमार्थं महर्षिः पतञ्जलिः अष्टाङ्गयोगस्य वर्णनं कृतवान् अस्ति। यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिः च। समाधिः प्राप्तुम् अस्माभिः प्रथमं सप्ताङ्गानाम् अभ्यासः करणीयः। तदा एव वयं योगस्य वास्तविकस्वरूपम् अर्थात् समाधिम् अधिगन्तुं शक्नुमः। मान्यवराः, भवन्तः कक्षा कार्यशालादि माध्यमेन देशे विदेशेषु च छात्रान् योगशिक्षकांश्च प्रबोधयन्ति। सम्प्रति ज्ञातुम् इच्छामि यत् अद्यत्वे युवच्छात्राणां योगाध्ययनं प्रति कीदृशं चिन्तनम् अस्ति, अपि च वृत्तिदृशा च के अवसराः, कृपया संक्षिप्य प्रतिपादयन्तु। अद्यत्वे छात्राः योगं प्रति महतीं रुचिम् आददति। छात्राः एवं न अद्य सम्पूर्णं जगतः महता औत्सुक्य भावेन योगं पश्यति। योग द्वारा स्वसमस्यानां समाधानं च कर्तुम् इच्छति। योगेन सर्वेषां शारीरिक, मानसिक, आध्यात्मिक समस्यानां च समाधानं भवति। परन्तु अस्य कृते योगे श्रद्धा, विश्वास, नियमित रूपेण दीर्घकालिकः अभ्यासः च अपेक्षितः। सम्प्रति अग्रे चलामः। अपरं तथ्यं प्रति दिव्यानंद महोदयः भवतां वृत्ति विषये चर्चां कृत्वा निश्चयेन अद्यत्वे सः विद्याया नियुक्ते इति भावनया युवजनाः नियुक्तिः परां शिक्षां प्रतिम् आकृष्टा भवन्ति। तर्हि अद्य योग सम्बन्धाः अनेके वृत्ति अवसराः उपलभ्यन्ते। भारत सर्वकारः स्वस्य दूतावासेषु योग शिक्षकान् नियोजयति। एतदः अतिरिच्य सर्वकारः सर्वेषु शासकीय चिकित्सालयेषु, विश्वविद्यालयेषु, केन्द्रीय विश्वविद्यालयेषु, योगशालासु, स्वास्थ्य केन्द्रेषु, आरोग्य मन्दिरेषु च इत्यादिषु संस्थानेषु योग शिक्षकाणां नियुक्तिं करोति। तथा च निजी विद्यालयेषु, महाविद्यालयेषु, निगमिति समवायेषु च योग शिक्षकाणां नियुक्तिं भवति। अनेन जना शारीरिकं, मानसिकं, आध्यात्मिकं च लाभम् आप्नुवन्ति। सर्वाभिः समस्याभिः च मुक्तिम् अधिगच्छन्ति। अतः अद्यत्वे योगः वृत्ति दृष्ट्याः अपि उपकारकः वर्तते। मान्याः, अस्माभिः साकं संवादाय निजः अमूल्यकालः कल्पितः। तदर्थम् आकाशवाणी पक्षतः भवद्भ्यः भूरिशः धन्यवादाः। महोदय, भवते सर्वेभ्यः श्रोतृभ्यः आकाशवाण्यै च बहुशः धन्यवादाः। जयतु संस्कृतं, जयतु भारतं, जयतु योगः। श्रुतः अस्माभिः ज्ञानप्रदः साक्षात्कारः। प्रियाः बान्धवाः, अशेषे हि भारते संस्कृतभाषाम् अवलम्ब्य भूरिशः कार्यक्रमाः आयोज्यन्ते। तेषां कार्यक्रमाणां विवरणं प्रस्तौति सुषमा कुमारी। उत्तराखण्ड मुक्त विश्वविद्यालयस्य कुलपतिना प्रोफेसर दिनेश चंद्र लोहनी वर्येण केन्द्र संस्कृत विश्वविद्यालयस्य रघुनाथ कीर्ति परिसरस्य यात्रां विधाय तत्रत्य निदेशकं प्रोफेसर PVB सुब्रह्मण्यं समेत्य सर्वैः अध्यापकैः सार्धं मेलनं विहितम्। तेन तत्रत्य छात्राः सम्बोध्य परिसरेण समेत्य मुक्त विश्वविद्यालयस्य MOU समेधनार्थं स्वीय इच्छा अपि प्रकटिता। ICSSR NERC इत्यतयोः सह तत्त्वावधाने उत्तर पश्चिमीय संस्कृति भारतीय ज्ञान व्यवस्थायाम् इत्यस्मिन् विषयम् आलक्ष्य IKS सेल श्री किशन सरदा महाविद्यालय हेलाकण्डी द्वारा एकं सम्मेलनम् आयोजितम्। पञ्जीकरणार्थम् ऑनलाइन लिंक इत्यपि प्रेषितं जातम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य द्वारा
नेतृत्व एवं प्रबंधन तथा अनुसंधान केंद्र द्वारा समायोजितः नेतृत्व एवं प्रबंधन कार्यक्रमः आयोजितः। केन्द्रीय संस्कृत विश्वविद्यालयस्य संयुक्त निदेशकः प्रोफेसर गणेशट्टी पण्डितः राष्ट्रीय शिक्षक पुरस्कारार्थं चितः। कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपतिः एवं सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य पूर्व कुलपतिः प्रोफेसर हरिराम त्रिपाठी तस्य पत्न्याः मार्गीय दुर्घटनायां निधनं जातम्। राजकीय संस्कृत महाविद्यालये काजीपुर पटनायां नेक ग्रेड बी इत्यस्य कामेश्वर सिंह दरभंगा विश्वविद्यालयस्य अंगीभूत स्नातकोत्तर एकांशेन ऑनलाइन ऑफलाइन माध्यमयोः एकदिवसीया विशिष्ट व्याख्यानमाला समायोजिता। विषयः अत्र अवर्तत मानव जीवन में योग की आवश्यकता इति। मासेऽस्मिन् राजस्थाने जयपुरे ज्योतिष वेद वेदांग संस्कृत संस्थान द्वारा ब्रह्म गायत्री रहस्यं विषयमालक्ष्य विशिष्टं व्याख्यानम् आयोजितम्। अस्तु तावत् बालाः भवतां कृतेऽपि कथम् अस्माभिः विस्मर्यते। बालवल्लरी भागः अद्य एकां कथां श्रावयति अस्मदीय सहयोगी गणेश हेगडे। कथायाः शीर्षकम् अस्ति शठं प्रति शाठ्यम्। एकस्मिन् वने शृगालः बकः च निवसतः स्म। तयोः मित्रता आसीत्। एकदा प्रातः शृगालः बकम् अवदत्, मित्र, श्वः त्वं मया सह भोजनं कुरु। शृगालस्य निमन्त्रणेन बकः प्रसन्नः अभवत्। अग्रिमे दिने सः भोजनाय शृगालस्य निवासम् अगच्छत्। कुटिलस्वभावः शृगालः स्थाल्यां बकाय क्षीरोदनम् अयच्छत्। भोजनकाले बकस्य चञ्चुः स्थालीतः भोजनग्रहणे समर्था न अभवत्। अतः बकः केवलं क्षीरोदनम् अपश्यत्। बकः अचिन्तयत्, यथा अनेन मया सह व्यवहारः कृतः तथा अहमपि तेन सह व्यवहरिष्यामि। एवं चिन्तयित्वा सः शृगालम् अवदत्, मित्र, त्वम् अपि श्वः सायं मया सह भोजनं करिष्यसि। बकस्य निमन्त्रणेन शृगालः प्रसन्नः अभवत्। यदा शृगालः सायं बकस्य निवासं भोजनाय अगच्छत् तदा बकः सङ्कीर्णमुखे कलशे क्षीरोदनम् अयच्छत्। शृगालं च अवदत्, मित्र, आवाम् अस्मिन् पात्रे सहैव भोजनं कुर्वः। बकः कलशात् चञ्च्वा क्षीरोदनम् अखादत्, परन्तु शृगालस्य मुखं कलशे न प्राविशत्। अतः बकः सर्वं क्षीरोदनम् अखादत्। शृगालः च केवलम् ईर्ष्यया अपश्यत्। शृगालः बकं प्रति यादृशं व्यवहारम् अकरोत्, बकः अपि शृगालं प्रति तादृशं व्यवहारं कृत्वा प्रतीकारम् अकरोत्। आत्मदुर्व्यवहारस्य फलं भवति दुःखदम्, तस्मात् सद्व्यवहर्तव्यं मानवेन सुखैषिणा। प्रियाः श्रोतृवर्याः, एकं भारतं श्रेष्ठं भारतमिति अनुभागं स्वीकृत्य आगतः ललित मोहनः तिवारी, यो हि भाषां निबद्धानि विभिन्नानि वाक्यानि प्रस्तौति। भारतदेशे शिक्षक दिवसः सितंबर मासस्य 5वें दिने आयोज्यते। भारत देश में शिक्षक दिवस 5 सितंबर को मनाया जाता है। उड़िया भाषा में भारत देशरे शिक्षक दिवस 5 सितंबरे पालित हुए। अयं दिवसः डॉक्टर सर्वपल्ली राधाकृष्णस्य जन्मदिने आयोज्यते। यह दिन डॉक्टर सर्वपल्ली राधाकृष्णन के जन्म दिवस पर मनाया जाता है। ओडिया भाषा में यही दिन डॉक्टर सर्वपल्ली राधाकृष्णन का जन्मदिनरे पालन करा जाए। ते अस्मान उचित दिशायां अग्रे नेतुम प्रेरयन्ति। वे हमें सही दिशा में बढ़ने की प्रेरणा देते हैं। ओडिया भाषा में से आमकु ठिक दिशारे आगकु बढ़िबा पाई प्रेरणा दियेथान्ति। अस्माभिः स्वशिक्षकाणां सदा सम्मानं करणीयम्। हमें अपने शिक्षकों का हमेशा सम्मान करना चाहिए। ओडिया भाषा में आमको निज शिक्षक सदा सम्मान करिबा उचित। प्रियाः श्रोतारः, भवतां प्रतिक्रियाः अस्मान् कार्यक्रमे अभिनवताम् आनेतुं प्रेरयन्ति। अतः निवेदयामि यत् भवन्तः आकाशवाण्याः प्रसार्यमाणानां संस्कृतकार्यक्रमाणां विषये निजप्रतिक्रियाः nstsanskrit@gmail.com इत्यस्मिन् ईमेल सङ्केते प्रेषयन्तु। अधुना समागतास्ति कार्यक्रमस्य समापनवेला। आगामिनि रविवासरे अस्मिन्नेव समये पुनः एकदा नवीनं क्षणं समादाय उपस्थिताः भविष्यामो। वयं तावत्पर्यन्तं नमो नमः।